कासनाधि नित्य नैमित्तिक उपसंख्यार्चन महाहविन्निवेदिता सदा विष्णु सन्निहित गजवान्याचार्यात्मिक पाठक परिचारकारीः वृद्धिर्भूयाद् भवन्तो महान्तो गृह्णन्तो दिव्यालके कृतधान्यत्यस्यास्य देवदेवस्य भगवतो नारायणस्य श्रीभूतमेतस्य श्रीप्रसन्नवेङ्कटरमस्वामिनः नित्यम् अष्टोत्तर राजोपचार महाहविन्निवेदितो भूयाद् भवन्तो महान्तो गृह्णन्तो अस्मिन् दिव्यालके कृतधान्यत्यस्य अस्य देवदेवस्य भगवतो नारायणस्य श्रीयःपदे पुरुषोत्तमस्य श्रीमद्गलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूसमेत श्रीप्रसन्नवेङ्कटरमणस्वामिनः अनुग्रहप्रसादेन अत्रागतानां सर्वेषां प्रधानाधिकारिणाम् अधिकारिणाम् ऐन्द्रमैश्वर्यम् अत्रागतानां सर्वेषां भक्तजनानां च क्षेमस्थैर्यम् विद्धया तनुवाचया अनाविद्धयेत्यना विद्धया तनुवा जय जय तनुवा तनुवा जय त्वं जय तनुवा तनुवा जायतामास्मिन्नस्मिन्नाजायतां जायतामास्मिन् आस्मिन्नस्मिन्नास्मिन् राष्ट्रे राष्ट्रे अस्मिन्नास्मिन् राष्ट्रे